गौतमस्य कणादस्य कपिलस्य पतञ्जलेः व्यासस्य जैमिनेश्चापि षडेव दर्शनानि। एवं महर्षिणां येषां माध्यमेन दर्शनानाम् आरम्भः जातः। एकैकस्य दर्शनस्य प्रवर्तकः एकैकः मुनिः। तथैव तेषां वेदेषु लोककल्याणार्थं विविध विषयाः वर्णिताः सन्ति। यस्मै आचार्याय यः विषयः अभिप्रेतः प्रियः अथवा श्रेयस्करः तस्मिन् काले तैः अनुभूतः तान् विषयान् स्वीकृत्य एकैकः आचार्यः एकैकस्य दर्शन परंपरायाः आरम्भं कृतवान्। तेषु स्वज्ञान साधना निमित्तम् एकैकः विषयः तैः स्वीकृतः। यथा शास्त्र शब्दः दर्शनमपि एकं शास्त्रं। शास्त्रं नाम शासनात् शंसनात् शास्त्रं शास्त्रम् इत्यभिधीयते। शास्त्र शब्दे धातु द्वयमस्ति। शास् अर्थात आज्ञार्थं, शंस इत्युक्ते प्रकटनार्थं वर्णनार्थं च। तत्रापि प्रकारद्वयं भवति। एकं विधिशास्त्रं, द्वितीयं निषेधशास्त्रम्। एकत्र विधानं भवति, एकत्र निषेधः भवति। विधानं विधिशास्त्रं नाम श्रुति स्मृति प्रतिपादित कर्म करणीयम्। दर्शनशास्त्रे इदमेव सर्वं विशद चर्चा भवति, वर्णनं भवति। श्रुति आदिषु यत् कर्म करणीयं तस्य बहुधा चर्चा अस्ति। किं करणीयं तद् विधिशास्त्र रूपेण स्वीक्रियते। यानि कार्याणि न करणीयानि श्रुति स्मृति निंदित कर्म तद् न करणीयम् इत्येव। अर्थात् शास्त्रस्य पादद्वयम्, एकं विधानं करोति, एकं निषेधं करोति। एवं दर्शनेषु अपि तानि कर्माणि यानि करणीयानि तस्य वर्णनं, यानि न करणीयानि तस्य वर्णनम्। आहत्य सर्वेषु षट्सु आस्तिक दर्शनेषु इदमेव पादद्वयम् अस्ति, येन दर्शनशास्त्रम् अग्रे अग्रे प्रवर्तते। दर्शन शब्दस्य व्युत्पत्ति लभ्यः अर्थः दृश्यते अनेन इति दर्शनम्। दर्शनम् इत्युक्ते वयं सामान्यतः नेत्राभ्यां पश्यामः, तदपि दर्शनमेव उच्यते। किम् अत्र वैशिष्ट्यं, येन एकस्य शास्त्रस्य नाम एव दर्शनं कृतम् इति वयं जानीमः। महात्मा बुद्धस्य बाल्यकालस्य नाम सिद्धार्थः इति आसीत्। परन्तु यदा तेन ज्ञानं प्राप्तं, तद् ज्ञानप्राप्ति अनन्तरं तस्य अपरमपि एकं नाम प्रसिद्धं, विश्वप्रसिद्धं। तद् नाम वयं जानीमः, तस्य नाम आगतं तथागतः। अर्थात महात्मा बुद्धः सिद्धार्थः यदा आसीत्, मनसि जिज्ञासा आगता, बहुविध प्रश्नाः आगताः, जगतः व्यवहारं सर्वं दृष्ट्वा तस्य मनसि यदा जिज्ञासा जाता, साधना कृता, साधनानन्तरं यत् विवेकज्ञानं जातं। विवेकज्ञानं नाम यत् जगति यथा अस्ति तथा दर्शनस्य तस्य दृष्टिः तेन प्राप्ता। तदा तथा गतः इति नाम आगतः। यत् यथा अस्ति तत् तथैव पश्यति इति तथागतः। दर्शनशास्त्रम् अपि जगति यत् यथा अस्ति तत् तथा द्रष्टुं सामर्थ्य प्रतिपादनं, विवेक ज्ञानं, विशेष ज्ञानं, पुरुषान्यता ख्याति ज्ञानं यत् प्राप्यते तेन एव जगतः स्वरूपं, प्रकृतेः जडत्वस्य, चेतन पुरुषस्य आत्मनः ब्रह्मणः स्वरूपस्य प्रतिपादनं भवति। तर्हि एतादृशं दर्शनं नाम दानस्य पृष्ठतः एकं लघु प्रसंगं वदामि। एक रेड्डी बन्धु पति पत्नी द्वौ अपि काशीम् आगच्छतः। पत्न्याः तु धर्मकार्ये बहु गतिर्न आसीत्, इच्छा रुचि तावती न आसीत्। तस्याः तु आकर्षण विषयः वाराणस्यां किं किं द्रष्टुं, किमपि क्रेतुं किम् अस्ति इति सर्वं तस्याः तदेव लालसा। एकस्मिन् दिने आपणं गताः। पत्नी अग्रे अग्रे, रेड्डी महोदयः पृष्ठे पृष्ठे। किञ्चित् अग्रे गत्वा सा वेगेन प्रत्यागतवती, रेड्डी गारु पॉकेट चेयंडी, पॉकेट रिक्तं करोतु इति। अर्थात् कोशे यावत् धनमस्ति सर्वं ददातु।
रेड्डी महोदय पृष्टवान् किं जातं किमर्थं? तदा सा वदति पत्नी तस्य अरे महोदय पश्यतु सूती साड़ी 5 रूप्यकाणि, नाइलन साड़ी 7 रूप्यकाणि, सिल्क साड़ी 10 रूप्यकाणि। माय गॉड, हैदराबाद मध्ये सिल्क साड़ी, बनारसी सिल्क साड़ी मिनिमम 3000 रुपीस् एकस्य मूल्यम् अस्ति। अतः अधिकाधिकं क्रयणं कृत्वा वयं गत्वा भाग्यनगरे हैदराबादे वितरणं कुर्मः, विक्रयणं कुर्मः। तदा रेड्डी महोदयः उक्तवान्, अरे महोदय भाग्यवती सुन्दरी अवधानेन पश्यतु, एतत् शाटिकायाः आपणः न, एतत् तु लाण्ड्री शॉप अस्ति। एकस्य सूती शाटिकायाः आयरन् कर्तुं 5 रूप्यकाणि, सिल्क शाटिकायाः आयरन् कर्तुं 10 रूप्यकाणि तथा मूल्यं लिखितम् अस्ति। भवती चिन्तयति शाटिकायाः विक्रयणस्य मूल्यं। पश्यतु, सा दृष्टवती सम्यक्, परन्तु यथा लिखितम् आसीत् तत् तथा न दृष्टवती। वयमपि जगत् पश्यामः, परन्तु यथा अस्ति किं तथा वयं पश्यामः। यत् यथा अस्ति तत् तथा दर्शनस्य सामर्थ्यं ददाति इदं दर्शनशास्त्रम्। अतः वदामः, वी आर सीइंग एक्चुअली बट नॉट फैक्चुअली। सा महिला अपि दृष्टवती यत् तदेव उक्तवती, परन्तु फैक्ट यत् आसीत्, अन्तः विद्यमानं यत् आसीत् तत् सा द्रष्टुम् अशक्ता। वयमपि जगत् विषये तथैव पश्यन्तः स्मः। एवं फिलॉसफी इति शब्दः अस्ति, दर्शनस्य आङ्ग्लशब्दः। वयं दर्शनं वदामः संस्कृतेन, आङ्ग्लभाषया फिलॉसफी। एतत्तु ग्रीक शब्दः अस्ति फिलॉसफी। तत्र शब्दद्वयम् अस्ति, फिलोस् एवं च सोफिया। फिलोस् अर्थात् अनुरागः, सोफिया अर्थात् विद्या। द्वयोः अपि यदा मेलनं कुर्मः तदा शब्दः आयाति। विद्यायां यस्य अनुरागः भवति सः एतादृश दर्शनशास्त्रे प्रवेशं करोति, अध्ययनं करोति, साधनां करोति, अभ्यासं करोति, तत् तत्त्वं ज्ञातुं प्रयासं करोति। एवं यदा विद्यायाम् अनुरागः उत्पद्यते तदा न केवलं दर्शनशास्त्रे प्रवेशः, तत् केवलं दर्शनं न भवति, अपितु अस्माकं कृते तु तत् सुदर्शनं भवति। एवं फिलॉसफी शब्दः अर्थात् विद्यायाम् अनुरागः। तत्र भारतीय दर्शनस्य या परंपरा, तस्मिन् आस्तिक दर्शनं नास्तिक दर्शनं च इति परंपरा द्वयम् अस्ति। द्वयोर्मध्ये वयं पश्यामः भेदाः। आस्तिक दर्शने सांख्यं, योगः, न्यायः, वैशेषिकः, मीमांसा, वेदान्तः। एवं आस्तिक दर्शनानां 6 भागाः सन्ति, 6 प्रकाराः। तथैव नास्तिक दर्शने अपि चार्वाकः, जैनः, माध्यमिकः, योगाचारः, सौत्रान्तिकः, वैभाषिकः। एवं 6 आस्तिक दर्शनानि, 6 नास्तिक दर्शनानि। द्वितीया अपि एका धारा अस्ति दर्शनेषु, भारतीय दर्शनेषु। आस्तिक दर्शने, नास्तिक दर्शने यथा सांख्यं योगः, सांख्य योगः। एवं गीतायामपि आगच्छति, अन्येपि वदन्ति आभणकं सांख्यं च योगं च पृथक् बालाः प्रवदन्ति। अर्थात् द्वयोः अपि प्रतिपादनम् एकं सूत्रस्य, एकं तस्य प्रायोगिकस्य प्रतिपादनं करोति इति कृत्वा सांख्यं योगम् इति पादद्वयम् अस्ति। शास्त्रं तु एकस्य एव विधानं कृत्वा तस्य प्रयोजनं करोति। तथैव न्यायः, वैशेषिकः पृथक् न इति एकमेव मत्वा मीमांसा, वेदान्तः अपि एकः भागः कृतः। एवं त्रिधा एव आस्तिक दर्शनानां विभागः। तथैव नास्तिक दर्शनानाम् अपि विभागः त्रिधा एव कृतः, चार्वाकः, बौद्धः, जैनः। इदानीं संस्कृतभारत्या एतत् शास्त्रपरिचयवर्गे वयम् आरम्भे न्यायशास्त्रस्य परिचयं प्राप्तवन्तः, तदनन्तरं मीमांसायाः, तत्पश्चात् सांख्यस्य, अनन्तरं योगस्य। इदानीं वेदान्तशास्त्रस्य परिचयं कारयन्नस्ति श्रीराम महोदयः। इतः परं श्रीराम महोदयः एतस्य विषयस्य अग्रे अनुवर्तनं करोति। धन्यवादाः। भवतां केवलं दर्शनस्य एवं विभागः, आधारभूतभागः द्रष्टुम् एव एषः अवसरः कल्पितः आसीत्। अग्रे श्रीराम महोदयाः। ओम ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो नमो वंश ऋषिभ्यो नमो महद्भ्यो नमो गुरुभ्यः। सर्वान्
ज्येष्ठान् प्रणम्य वेदांत शास्त्र परिचय वर्गस्य द्वितीय दिने वयं सर्वे प्रवेशं कुर्मः। मिलित्वा अस्य शास्त्रस्य अनुसन्धानं वयं करिष्यामः। वेदांत शास्त्रस्य अनुसन्धानकरणे कदाचित् केषाञ्चित् क्लेशः यदि अनुभूयते तर्हि सावकाशं मन्दं मन्दं यदि वयं गच्छामः तदा एतस्य अवगमनं साध्यमेव। कारणम् एतत्तु अस्माकं जीवनेन सह सम्बद्धं कार्यमेव अस्ति। अतः अस्माकं विषये वयं चिन्तयामः, न तु अन्यस्य कस्यचित् विषये। अतः ह्यः वयं ईश्वरस्य तटस्थलक्षणं स्वरूपलक्षणम् इति विषये किञ्चित् दृष्टवन्तः। तटस्थलक्षणं तु उपलक्षणं, किन्तु स्वरूपम् आयासं विना ज्ञातुम् उपयुज्यते तटस्थलक्षणम्। स्वरूपलक्षणं किं? सत्यं ज्ञानम् अनन्तं ब्रह्म इति। आनन्दः इदमेव स्वरूपलक्षणमस्ति। तत् लक्षणं यदा विवृणोति तदा महावाक्यं गुरोः उपदेशः च एतदेव तव स्वरूपम् इति तं प्रदर्शयति। यथा वयं दृष्टवन्तः सुषुप्त्यवस्था उदाहरणत्वेन, मोक्षावस्था अनयोः मध्ये भेदः अज्ञानमेव अस्ति, अन्यः भेदः कोऽपि नास्ति। सुषुप्तौ अज्ञानमस्ति, मोक्षावस्थायां तद् अज्ञानं नास्ति। एतस्मिन् सन्दर्भे तत्त्वमसि इति महावाक्यं ईश्वरस्य स्वरूपलक्षणं प्रदर्शितं सत् एतदेव भवतः स्वरूपम् इति यदा दर्शयति तदा कश्चन प्रश्नः उदयात्, किमर्थम् ईश्वरः निरूपणीयः इति। जीवः शरीरात् भिन्नः अस्ति, सूक्ष्मशरीरात् भिन्नः, अज्ञानात् भिन्नः, तस्य सच्चिदानन्दरूपम् अस्ति। अलम् एतावता, एतच्च महावाक्येनैव बोध्यते, अहं सच्चिदानन्दस्वरूपः अस्मि इति। अयमेव अस्य वाक्यार्थः अवगन्तुं शक्यः। तर्हि अत्र ईश्वरनिरूपणस्य आवश्यकता का? त्वं पदार्थस्य शोधनमात्रेण अयमर्थः सिद्ध्यति। अत्र श्रुत्या किञ्चित् विवक्षितमस्ति। बृहदारण्यकश्रुतिः एवं वर्णयति, महावाक्यजन्य बोधोत्तरं तादृशबोधस्य विवरणं करोति। ब्रह्म वा इदमग्र आसीत् तदात्मानमेव अवेत्। कथम अवेत्? अहं ब्रह्मास्मि इति अवेत् इत्युक्ते अजानात्। तस्मात् तत् सर्वम् अभवत्। तस्मात् तत् सर्वम् अभवत्। भवन्तः पश्यन्तु, अहं ब्रह्मास्मि इति अवगच्छामि चेत् अहमेव ब्रह्म अस्मि इत्येव मतिः स्यात्। अन्ये 10 जनाः सन्ति, प्रत्येकं जनः जानाति अहं ब्रह्म एवं न तस्य अवगमनम्। अनया रीत्या अस्माभिः नावगन्तव्यम्। अत्र तु अहं यदा ब्रह्म तदा इदं सर्वं ब्रह्म। ब्रह्म वा इदम् अग्र आसीत् तस्मात् तत् सर्वम् अभवत्। सर्वभूतेषु चात्मानं ततो न विजुगुप्सते। केवलम् अस्मिन् शरीरे अहं ब्रह्म अस्मि इति बोधः न, सर्वेषु शरीरेषु एतद् ब्रह्म इति भानमस्ति। यदि त्वं पदार्थस्य शोधनं क्रियते, सः अवगच्छेत् यत् मम यत् परिच्छिन्नं स्वरूपं तत् सच्चिदानन्दात्मकम्। सोऽपि सच्चिदानन्दात्मकः। एवमेव अन्योपि अवगच्छेत्, एकमेव आत्मतत्त्वं सर्वेषु शरीरेषु इति एतन्मात्रेण न भवति। महावाक्यं किं वदति? महावाक्यं तु सर्वेषु शरीरेषु इदम् एकमेव तत्त्वं वर्तते इति बोधयति। इदमस्ति अद्वैतम्। अद्वैतम् इत्युक्ते एतदस्ति एकम् अनुपश्यतः, न तु एकत्वम् अनुपश्यतः। ह्यः वयं तस्मिन् विषये विस्तरेण दृष्टवन्तः। तत्र
धर्मबोधकशब्दस्य अर्थः तु तत्रैव तिष्ठति। एवं यः पश्यति तस्य को मोहः कः शोकः, यः एकम् इति पश्यति। यदि अहं ब्रह्मास्मि अन्ये सर्वे अन्ये भवन्ति तदानीं शोकः मोहः एव कष्टम् इतोपि अनुवर्तते। तस्मात् एतादृशम् आत्मानं बोधयितुमेव वेदान्ताः प्रवृत्ताः। इदमेव वस्तुतया ऐक्यं नाम। अहम् एतदेव तात्पर्यं वेदान्तानाम् इति बोधयितुं बादरायणाचार्याणाम् एकं सूत्रम् उपस्थापयामि संक्षेपेण। यद्यपि बादरायणाचार्यैः केवलं महावाक्यानि आश्रित्य अधिकरणं न प्रवर्तितं ब्रह्मसूत्रेषु, तथापि यतः यत्र तात्पर्य संदेहः भवति तत्रैव निर्णयः करणीयः, तदा एव संदिग्धे न्यायः प्रवर्तते इति वदन्ति। सिद्धं चेत् पुनः विचारणायाः आवश्यकता नास्ति। शास्त्रकारैः यः हेतुः यो वा दृष्टान्तः प्रदर्श्यते स हेतुः सिद्धः भवेत्, दृष्टान्तः सिद्धः भवेत्। सः असिद्धः चेत् तेन बादरायणाचार्याः कीदृशं शास्त्रतात्पर्यम् अस्माकं मनसि स्थापयन्ति इति वयं ज्ञातुं शक्नुमः। प्राणस्तथानुगमात् इति अधिकरणं वर्तते। एतदस्ति कौशीतकी ब्राह्मणोपनिषदः। एवं कौशीतकी ब्राह्मणोपनिषत् इति एका उपनिषद् वर्तते। तत्रत्यं वाक्यसन्दर्भम् आस्पदं कृत्वा विचारः प्रवृत्तः। लघु घटना। कश्चन प्रतर्दनो नाम राजा इन्द्रस्य बहु साहाय्यं कृतवान् युद्धे। तेन इन्द्रः युद्धे जयं प्राप्तवान्। प्रसन्नः इन्द्रः वरं वृणु इति तं वदति। तदा प्रतर्दनः अतीव मेधावी। अत्यन्तं हितः वरः वरणीयः, त्वमेव मे वृणीष्व यं त्वं मनुष्याय हिततमं मन्यसे। अग्रे प्रकाशि अग्रे गच्छ इति सः वदति। त्वमेव मे वृणीष्व यत् त्वं मनुष्याय हिततमं मन्यसे। वेदान्ते एवं प्रथा वर्तते यत् हिततमम् उपदेशं यदि पृच्छति तर्हि हिततमत्वम् अन्य कस्यापि नास्ति, ब्रह्मणः एव हिततमत्वम् अस्ति। यदि ईश्वरस्य समीपं वैकुण्ठं गत्वा कैलासं गत्वा पृच्छति चेदपि ईश्वरः किम् उपदिशति इत्युक्ते आत्मनः स्वरूपं पश्यतु इत्येव उपदिशति, अन्य कस्यापि उपदेशं न करोति। एवञ्च आत्मतत्त्वं यथा हिततमं तथा अन्यत् किमपि भवितुं नार्हति। तर्हि इदानीम् इन्द्रस्य प्रतिवचनं तत्र अस्मिन् अधिकरणे ब्रह्मतत्त्वम् उपदिष्टं। प्राणोऽस्मि इति तत्र प्राणशब्दः अस्ति। ब्रह्म एव विवक्ष्यते, तत्र निर्णयः कृतः। ब्रह्म एव तत्र उपदिष्टम् इति अन्ते निर्णयः कृतः। इन्द्रः किं वदति? मामेव विजानीहि इति इन्द्रस्य प्रतिवचनम्। इन्द्रः कथं मामेव विजानीहि इति प्रयोक्तुं शक्नोति? ब्रह्म एव विजानीहि अथवा प्राणमेव विजानीहि इति वक्तव्यमासीत्। अथवा माम् इत्युक्ते मा इति ब्रह्मशब्दस्य नामान्तरमपि नास्ति। तर्हि तत् कथम्? एतस्य उपपादनार्थं शास्त्रदृष्ट्या उपदेशो वामदेववत् इति वदति। शास्त्रदृष्टिः का? वस्तुतः शास्त्रं कथं पश्यति इत्युक्ते अहं ब्रह्मास्मि इति दृष्टिः शास्त्रदृष्टिः। यदा इन्द्रः अहं ब्रह्मास्मि इति पश्यति तदा तेन ब्रह्मोपदेशः क्रियते चेत् मामेव विजानीहि इति वदेत्। किञ्चित् मन्यतां साक्षात् परमात्मनः सकाशे प्रतर्दनो गतः, हिततमम् उपदिश इति पृच्छति। तर्हि परमात्मा किं वदेत्? मामेव विजानीहि इति वदेत्। कुतः एवं वदति? इन्द्रोऽपि अहं ब्रह्मास्मि इति पश्यति, तया दृष्ट्या वदति मामेव विजानीहि। इन्द्रं विजानीहि इति अत्र अर्थः न, एषा एव शास्त्रदृष्टिः।
इन्द्रं विजानीहि अत्र नार्थः मामेव विजानीहि। भगवद्गीतासु एवमेव प्रयोगः, यत्र यत्र अस्मच्छब्दस्य प्रयोगं भगवान् पश्यति वदति तदा तस्य तात्पर्यं माम् अनुस्मर इत्युक्ते आत्मस्वरूपम् अनुस्मर इत्येव अर्थः अस्माभिः स्वीकरणीयः। ब्रह्मैव विजानीहि इति अर्थः। इयं दृष्टिः बादरायणाचार्येण शास्त्रदृष्टिपदेन व्यवह्रियते। शास्त्रतात्पर्य विषयीभूता दृष्टिः इयम्। एतद्विषये निर्णयार्थं सूत्रान्तरं किमपि नास्ति, सिद्धवदुच्यते। एवञ्च अहमेव ब्रह्मास्मि इत्युक्ते सन्देहो मा भूत् इत्येतदर्थं सूत्रकारः दृष्टान्तं वदति। वामदेववत्, वामदेवः इति कश्चन ऋषिः यश्च गर्भादेव ज्ञानी आसीत् इति उपनिषत्सु श्रूयते। मामेव विजानीहि इति वामदेवः न उक्तवान्। वामदेवः यथा मामेव विजानीहि इत्यवदत् एवम् इन्द्रः वदति इति सूत्रार्थः न। वामदेवः वदति, उपनिषदि प्रसिद्धम्, अहम् अनुरभवम् सूर्यश्च अभवम्। अयं वामदेवः कदा सूर्यः अभवत्? अयं वदति अहं सूर्यः अभवम्, मनुः अभवम्। तत्र तात्पर्यं नास्ति। तस्य गर्भदशायामेव आत्मदर्शनं यदा जातं तदा सर्वेषु मनुः सूर्यः इति किं सर्वं जगत् यत् वर्तते तत्र व्याप्तम् आत्मतत्त्वं तेन दृष्टम्। इदमेव आत्मतत्त्वम् उपाधिवशात् तन्नाम भजते इति यदा ज्ञातं तदा सः पश्यति अहमेव मनुरभवम् सूर्यश्च अभवम् इति। एवञ्च सर्वत्र एकम् आत्मतत्त्वं पश्यन् ऋषिर्वामदेवः प्रतिपेदे इति सर्वात्मभावं प्रकटयितुम् अहं मनुरभवम् सूर्यश्च अभवम् इति सः वदति। श्रुतेः वचनमिदं। वस्तुतः श्रुतिः कथञ्चित् एतं भावं बोधयितुम् इच्छति। श्रुतेः अन्यत् किमपि लक्ष्यं नास्ति। श्रुतेः एकमेव लक्ष्यमस्ति, अस्माकं सर्वेषाम् आत्मज्ञानप्रदानम् इत्येकमेव लक्ष्यमस्ति। साक्षात् वक्तुं श्रुतिः न शक्नोति, यया कयाचित् विधया इमम् अर्थं बोधयितुं प्रभवति। ब्रह्मानुभवस्य स्वरूपम् एवं वामदेव मुखात् वर्णयति। तथा च आत्मनः स्वरूपं यद् ज्ञातव्यं, ब्रह्मास्मि इति अहम् अस्मिन् शरीरे ब्रह्म अस्मि इति विवक्षितः अर्थः न। अहं ब्रह्मास्मि इति महावाक्यस्य अर्थः कथं स्वीकरणीयः इत्युक्ते सर्वभूतेषु चात्मानं ततो न विजुगुप्सते, अयमेव विवक्षितः अर्थः। इदमेव वस्तुतया शास्त्रप्रतिपाद्यं जीव ब्रह्म ऐक्यम्। शास्त्रार्थाः बहवः प्रचलन्ति, परन्तु एषः अस्माकम् अनुभवस्य विषयः। अनुभवः इत्युक्ते अस्माभिः आलोचनीयं, शास्त्रजन्य बोधोत्तरं यः अनुभवः सः अनुभवः अत्र विवक्षितः। अन्यथा पूर्वं यदा अनुभवः उक्तः, अहं मनुष्यः, अहं संसारी, अहं पाप पुण्यस्य फलभाक्, अहं ईश्वरो न, एवमेव अनुभवः न, किन्तु सः विरुद्धः अनुभवः। अतएव शास्त्रप्रामाण्यं प्रमुखं कर्तव्यं। तदनन्तरं स्वानुभवः तदनुकूलो भवति वा न वा इति साधकेन चिन्तनीयम्। अतः शास्त्रप्रामाण्यम् अनुसृत्य साधकः यदा स्वात्मानं स्वानुभवं परीक्षते तदा तादृश्यः उपपत्तयः स्फुरन्ति, येन शास्त्रीयः विषयः अनुभवपथम् आगच्छति इति वयं विश्वसितुं शक्नुमः। अतः यद्यपि अद्वैतम् इत्युक्ते झटिति जनानां मनसि भिन्न भिन्न धारणाः आगच्छन्ति, जीव ब्रह्म ऐक्यं सर्वम् एकम् इति विपरीतं कदाचित् प्रतिभाति। लौकिकानां प्रतिभासः स्यात्, तथा प्रतिभासतां नाम तत्र तेषां दोषः इति न, परन्तु शास्त्रप्रतिपाद्यं तत्त्वम् अवगन्तुं तु शास्त्रीय प्रक्रियया पदार्थाः अवगन्तव्याः। तया प्रक्रियया तु इदं शाश्वतीं शान्तिं प्रतिष्ठापयितुम् अलं भवति इति अस्माकं सिद्धान्तः। इति अस्माकं सर्वेषां सिद्धान्त
विषयः। वयम् इदानीम् अग्रिमम् एकं विषयं प्रति गच्छामः। वेदान्त इत्युक्ते नूतनतया किमपि वक्तुं न जानामि, नूतनतया किमपि वक्तव्यम् इत्यपि नास्ति। विद्यमानस्य अनुसन्धानं वयं कुर्मः। शंकराचार्यः दशश्लोकी इति एकं स्तोत्रग्रन्थं रचितवान्। तत्र 10 श्लोकाः सन्ति। तस्मिन् अन्तिमे सर्वम् उक्त्वा न भूमिर् न तोयं न तेजो न वायुः न खं नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेकोवशिष्टः शिवः केवलोऽहम् इति श्लोकाः एवं गच्छन्ति। तत्र अन्तिमा काचित् पङ्क्तिः अस्ति, कथं वेदान्त सिद्धं ब्रवीमि इति शङ्करः 10 श्लोक्यां समापयति। किन्तु कथं वक्तुं शक्यते इत्युक्ते वेदांत शास्त्रं नैव वक्तुं शक्यते इति नास्ति। यथा वक्तव्यं तथा वक्तव्यं, नो चेत् वेदांत सिद्धं ब्रवीमि इति विरोधः स्यात्। वेदांत सिद्धः इत्युक्ते किं? वेदांत वाक्यैः परम तात्पर्य रूपेण बोध्यमानम् इति तत्र अर्थः। वेदांत वाक्यैरपि एतद् आत्मतत्त्वं बोधयितुम् अशक्यम् इत्युक्ते वेदांत सिद्धम् इति कथं वदामः? वेदांत वाक्यानि एव शरणं। कथं ब्रवीमि इति कथं समाधानं कुर्मः इत्युक्ते शक्तिवृत्त्या न शक्यते, लक्षणावृत्त्या वक्तुं शक्यते। ह्यः एतदेव वयं जहल्लक्षणा अजहल्लक्षणा इति किञ्चित् विवेचनं कृतवन्तः। मुख्यार्थं त्यक्त्वा लक्षणया विद्यमानम् अर्थं यदा स्वीकरोति तस्य नाम लक्षणा इति उच्यते। यतः वेदांत तत्त्वानि एव आत्मतत्त्व निरूपणे प्रमाणभूतानि। यत् बोधयितुं वेदांत वाक्यानि प्रवृत्तानि तत् तथैव बोधनीयम्। तदा एतत् वेदांत प्रवचनं भवति, नो चेत् अन्यथा भवति। मया नूतन शैल्या वेदांत विचारः प्रतिपादनीयः नास्ति। श्रुतिः वेदांत वाक्यानि यथा बोधयति तथा वेदांत सिद्धं ब्रवीमि इति शंकराचार्यस्य वाक्यानाम् अर्थः स्वीकरणीयः। वेदांत वाक्यानि यथा आत्मतत्त्वं प्रकाशयन्ति तथा बोधनीयम्। एषः एव वेदांत संप्रदायः। तत्र यथा प्रथमवाक्यं दृश्यते, एतदेव वेदांत शास्त्रे मुख्या काचित् रीतिः, निषेधमुखेन आत्मतत्त्वं निरूपणीयम्। नेति नेति इति तत्त्वं, नेदं यदिदम् उपासते, नेति नेति इत्यात्मा इत्येव एक फ्रेस् अपि सर्वदा आगच्छति। यन्नेति नेति इत् अतदृक्सृक्षवः अतत् उत्सृजन्ति। ने न इदं न इति यत् अतद्वस्तु अस्ति तस्य त्यागः भवति। कियत् पर्यन्तं करणीयं? सर्वं निषेधं कृत्वा यदन्ते अवशिष्टं भवति तदेव आत्मतत्त्वम् इति एषा वेदांत शैली। यदा वयं वेदांत शैलीं परिशीलयामः, कया शैल्या अस्माभिः वेदांत प्रतिपादनं करणीयम् इत्यपि किञ्चित् चिन्तनीयम्। अतः निषेधमुखेन आत्मतत्त्वं निरूपणीयं, बोधनीयम्। एषः एकः सम्प्रदायः। यत्किमपि वेदांत वाक्यं एवमेव भवति। तर्हि भवन्तः पृच्छेयुः, सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यत्र किमपि नेगेटिव् नास्ति खलु? अत्र पॉजिटिव् एव सर्वम् अस्ति। भवान् उक्तवान् निषेधः करणीयः इति। तत्र कथं निषेधमुखत्वम् इति प्रश्नः स्यात्। किन्तु यत् असत्य भिन्नं, यत् अज्ञान भिन्नं तत् इत्येव तस्य अर्थः कृतः वर्तते। लक्षणया तत्र एकं नेगेटिव् अपि आनीतम् अस्ति। मुख्यार्थः न गृह्यते, प्रैमरी मीनिंग न गृह्यते, यत् सेकेंडरी मीनिंग अस्ति, यतः तत्रैव तात्पर्यम् अस्ति।
अतः सत्यम् इत्युक्ते किं? यद् असत्यं नास्ति तत्। ज्ञानम् इत्युक्ते किं? यत् जडं नास्ति तत्। एवमेव यानि वाक्यानि विधिमुखानि इति भासेरन् तानि च विचारसमये निषेधात्मकान्येव इति ज्ञायते। एतद् वाक्यम् अस्माभिः प्रथमम् अङ्गीकरणीयं। वेदान्तशास्त्रप्रवेशे एतद् अस्माभिः अङ्गीकृत्यैव अग्रे गन्तव्यम्। अतः आत्मतत्त्वं निषेधमुखेनैव बोधयितुं शक्यम् इति अङ्गीकरणीयं प्रथमम्। न भूमिर् न तोयम्, उदाहरणार्थम् एतं श्लोकं स्वीकृतवान्। न तेजो न वायुः न खं नेन्द्रियं वा न तेषां समूहः, एवं न न न इति वदति। केषाञ्चित् स्वभावः सर्वं न न न इति निषेधं कुर्वन्ति। वेदान्तसाधनायाः किल कृते अतीव अनुकूलं तत्। कुत्रापि न स्थगनीयम्। अन्येषां स्वभावस्य निषेधं करोमि, स्वस्वभावम् अहं तथैव रक्षामि इति न, तस्यापि निषेधः करणीयः। अन्येषां स्वभावस्य निषेधं करोति कियत्पर्यन्तम् इत्युक्ते कियत्पर्यन्तं भवन्तः शक्नुवन्ति तावत् पर्यन्तं। पुनः यत्र निषेधं कर्तुं न शक्यते तत्र गत्वा स्थगितं भवति। अत्र वयम् उपनिषदः अनुसन्धानं कुर्मः इति चिन्तितवन्तः। तत्र अग्रे एकः मन्त्रः अस्ति, इन्द्रियेभ्यः पराह्यर्थाः अर्थेभ्यश्च परं मनः सा काष्ठा सा परागतिः इति। पुनः ततः अग्रे गमनं नास्ति, तदेव टर्मिनस् अस्ति इति उपनिषत् वर्णयति। इत्युक्ते यदा दृश्यानि गतानि सर्वाणि तदा तत् स्वस्वरूपं प्राप्य तिष्ठति। इत्युक्ते सः शून्यवादः वा न, एषः शून्यवादम् उपदिशति वा न, भयं मास्तु। निषेधावधिभूतम् एका परिधिः सीमा स्यात्। यतः निषेधकर्ता कश्चन स्यात्, सोऽपि गच्छेत्, अन्ते चैतन्यं मात्रं प्रकाशेत, तावत्पर्यन्तं निषेधं कृत्वा यद् अवशिष्टं लभ्यते तदेव आत्मतत्त्वम् इति स्वीकर्तुं शक्नुमः। एतन्मात्रं न, किमर्थम् अस्माभिः आत्मतत्त्वपर्यन्तं गन्तव्यम्? अन्यत् किमपि लौकिकं वस्तु भवतु, तस्य स्वरूपं बोधनीयं चेत् निषेधमुखेनैव बोधनीयम्। वयम् एकम् उदाहरणं द्रष्टुं शक्नुमः। शास्त्रकाराः अपि तद् उदाहरणं दर्शयन्ति। मृत् इत्युक्ते किम् इति कश्चित् आगत्य पृष्टवान्। मृत् इत्यस्य स्वरूपं दर्शयतु। तदा अपरः उक्तवान्, एकं घटं प्रदर्श्य, एषः घटः येन निर्मितः सा मृत्। तदा आक्षेपकर्ता प्रश्नकर्ता वदेत्, न न, अहं तस्य स्वरूपमात्रं पृच्छामि, मृदः स्वरूपं मात्रं बोधयतु। भवान् घटं प्रदर्शयन् अस्ति, अहं घटं न पृच्छामि, मृत् इत्युक्ते किम्? ओ एवं वा, एषः घटरूपेण दृश्यते, मृत् मात्रं ज्ञातव्यं वा इति तं स्वीकृत्य कुम्भकारस्य गृहं गच्छति। कुम्भकारगृहं गत्वा घटोत्पत्तिपूर्वं एषः घटः, एतत् घटोत्पत्तिपूर्वं तत् मृत्। तदा न न, एतत् एषः तु मृत्पिण्डः, मृत् न। अहं किं पृच्छामि? मृत् इत्यस्य स्वरूपं वदतु इति अहं पृच्छामि। एषः मृत्पिण्डः अस्ति। ओ एवं वा, अस्तु। गृहस्य पृष्ठभागं नयति, तत्र दर्शयति, न न न, एतदपि न, एतत् चूर्णमस्ति, मृत् न, चूर्णमस्ति। भवान् घटरूपेण दर्शयति, पिण्डरूपेण दर्शयति, चूर्णरूपेण दर्शयति, अन्यथा प्रदर्शयन् अस्ति। मया जिज्ञासितम् एतद् न, मम अभिप्रायः। इत्युक्ते इदानीं मम कथनस्य आशयः ज्ञातः वा? एवं कथं समाधानं दातव्यं? कुम्भकारगृहपर्यन्तं गन्तव्यं नास्ति, घटमेव प्रदर्शयतु। निषेधमुखेन एव घटस्य ये ये धर्माः गुणाः सन्ति तान् प्रदर्श्य घटत्वं कम्बुग्रीवादिमत्वं, कम्बुग्रीवादिमत्वम् इति वदामः खलु, तस्य एवम् आकारः, विन्यासशैली। घटः इति नाम, घटस्य स्वरूपं, घटस्य फीचर्स्,
सर्वं निषिध्य घटत्वं न कम्बुग्रीवादिमत्वं न नाम न स्वरूपं न यद अवशिष्यते सा एव मृत् एवं बोधनीयम्। उपाधि परिहान्या हेमादिरिव इति भामतीकारः वाचस्पति मिश्रः वदति। परिहानिः इत्युक्ते परित्यागः इत्यर्थः। उपाधेः परित्यागं कृत्वा स्वरूपं प्रदर्शनीयम्। कथञ्चिदपि पश्यतु विशिष्टस्वरूपत्वेनैव दृश्येत। तस्य विशेषणानि सर्वाणि अपसार्य सत्यम् उपाधिरूपेण एव दर्शनं तु भवति। दर्शनं भवेत् इत्युक्ते उपाधिः अपेक्षितः। तत् सर्वम् अपसार्य यद् अवशिष्टं तदेव अस्य वास्तवं स्वरूपम् एवं बोधनीयम्। एवमेव बोधनीयम्। इतोपि न अवगतम् इति सा वदति चेत् अन्य एकः मार्गः अस्ति। घटः शरावः एवं सर्वाणि पात्राणि संस्थाप्य अत्र सर्वत्र यद् अनुगतम् अस्ति तन्मात्रं किं भवान् ग्रहीतुं शक्नोति? एतेषु सर्वेषु मृत्पात्रेषु यद् अनुगतं तत्त्वम् अस्ति तद् भवान् गृह्णाति चेत् सा एव मृत्। अन्यथा अस्य अवबोधं वयं कदापि कारयितुं न शक्नुमः। यत्किमपि भवान् आनयतु सा शुद्धमृत् भवितुं नार्हति। अतः तस्य स्वरूपमात्रं बोधनीयं चेत्, स्वरूपमात्रं पाठनीयं चेत् निषेधमुखेनैव शक्यते। एषा वेदान्तरीतिः, एषः मृत्बोधनस्य सम्प्रदायः। तदा सः वदेत्, इदानीं भवान् मां घटस्य स्वरूपं बोधयतु, विधिमुखेन शक्यते खलु इति चेत् अद्वैत वेदांत संप्रदायानुसारं न शक्यम्। घटस्य स्वरूपम् इत्युक्ते किम्? अन्ये वदेयुः शक्यम् इति। वेदान्तानुसारं घटः इत्युक्ते घटस्य मात्रं यत् स्वरूपम् अस्ति तद् भवन्तः प्रदर्शयितुं न शक्नुवन्ति। यतः घटः दृश्यते खलु, अस्ति भाति प्रियम् इति सर्वस्य अधिष्ठान रूपेण विद्यमानस्य तत्त्वकारणेन तद् दृश्यते। अस्ति, घटः दृश्यते, घटः अस्ति। भो अस्ति इति यदस्ति तत् उपाधियुक्तस्य घटस्य न, किन्तु तद् अधिष्ठानभूतस्य आत्मस्वरूपस्य लक्षणमस्ति। अस्ति इत्येतत् आत्मस्वरूपबोधकलक्षणस्य फ्लेवर् विना घटं किञ्चित् पाठयतु। अस्ति भाति प्रियं रूपं नाम चेत्यंशपञ्चकम् आद्यत्रयं ब्रह्मरूपं जगद्रूपम् अथोद्वयम् इति पंच विद्यारण्यस्वामिनः पञ्चदश्यां विद्यमान एषः श्लोकः पाठनीयः भवति। एवं पश्यति चेत् आत्मतत्त्वपर्यन्तं गन्तव्यं नास्ति। लोके विद्यमानस्य यस्य कस्यचित् वस्तुनः स्वरूपं बोधनीयं, तस्य स्वरूपज्ञानम् इत्येतत् निषेधमुखेनैव शक्यं कर्तुम्। एषः एकः सिद्धान्तः। एतन् मनसि निधाय निषेधमुखेन बोधनम् इति विषये कश्चन ग्रन्थः अतीव प्रसिद्धः। संक्षेपेण तस्य शास्त्र वेदान्तशास्त्रग्रन्थस्य कञ्चित् परिचयं करोमि। तस्य ग्रन्थस्य नाम वयं सर्वे श्रुतवन्तः एव स्याम। ग्रन्थस्य नाम अस्ति खण्डनखण्डखाद्यम् इति। तस्य ग्रन्थस्य रचयिता अस्ति श्रीहर्षः। श्रीहर्षः खण्डनखण्डखाद्यम् इति ग्रन्थे एकं श्लोकम् एतदनुकूलतया वदति। सः एतं ग्रन्थं किमर्थं रचितवान् इत्युक्ते वेदान्त तत्त्वानां निर्धारणार्थं सः रचितवान्। सः आरम्भे कस्यचित् महाराजस्य राजसभायाम् आसीत्। ततः वैराग्यं प्राप्य सः सन्यासं स्वीकृतवान्। सः एतं ग्रन्थं रचितवान्। तस्य प्रसिद्ध अन्य ग्रन्थ सर्वैः ज्ञातः एव, नैषधम् इति अस्ति। सः वदति अभीष्टसिद्धावपि खण्डनानाम् अखण्डि राज्ञामिव नैवमाज्ञा तत्तानि कस्मान्न यथावदेव सैद्धान्तिकेऽप्यध्वनि योजयध्वम् इति। एषः कश्चन निषेधात्मकः वितण्डग्रन्थः। त्रैविध्यं वदन्ति, वाद
कथात्रैविध्यम् इति वदन्ति। वादः, जल्पः, वितण्डः इति। वितण्डग्रन्थे किम् अस्ति इत्युक्ते अन्येषां सर्वेषां मतानां खण्डनं क्रियमाणं भवति, स्वमतस्य समर्थनं न क्रियते। भवान् यत्किञ्चित् वदतु तस्य निषेधः क्रियते। एवं काचित् शैली अस्य ग्रन्थस्य। तत्र कश्चन उद्देशः तस्य अस्ति, तदग्रे वक्ष्यते। सः वदति निषेधं कर्तुम् अस्मिन् ग्रन्थे सः पूर्णं लैसेन्स् स्वातन्त्र्यं ददाति। खण्डनकर्तॄणां खण्डनाय कश्चन ग्रन्थः एषः। सः वदति कोऽपि जगतः व्यवस्थापनं कर्तुम् आगच्छति चेत् जगतः अनिर्वचनीयत्वं बोधयितुम् अहम् एतं ग्रन्थं रचितवान्। जगतः मिथ्यात्वं बहुधा निरूपितं चेदपि अस्माकम् अन्तः, अस्माकं मनः न प्रविशति तत् तत्त्वं। जगन्मिथ्या जगन्मिथ्या इति सर्वैः उच्यमानमस्ति, वयमपि शृणुमः, किन्तु तद् अस्माकम् अन्तः न अवतरति। किमर्थं जगन्मिथ्यात्वं न अवतरति? वारं वारम् अस्य मिथ्यात्वं स्वप्नतुल्यम् इत्यादि निरूपितं चेदपि किमर्थं न प्रविशति इत्युक्ते एतत् सर्वं व्यवस्थितं दृश्यते। इदानीम् अहम् एकं पुस्तकं पश्यामि, भवन्तः अपि तत् पुस्तकं पश्यन्ति इति चिन्तयतु। यथा इदानीम् अहम् एतत् स्लैड् पश्यन् अस्मि, भवन्तः अपि समानतया स्लैड् पश्यन्तः सन्ति। यः कोऽपि पश्यतु तद् दृश्यते, तद् दृश्यते एव। तर्हि कथं भ्रमत्वम् इति अस्माकं सर्वेषां संशयः भवति। कथं समाधानं वक्तव्यम् इत्युक्ते व्यवस्थितः चेत् भ्रमः इति वक्तुं न शक्यते वा इति प्रष्टव्यं। प्रथमं व्यवस्थितः भ्रमः, सः भ्रमः अपि व्यवस्थितः। वस्तुतः बहवः भ्रमाः व्यवस्थिताः न सन्ति। रज्जु सर्प विभ्रमे मम दृष्ट्या एव सर्पः, भवतः दृष्ट्या सर्पः नास्ति। स्वप्नम् अहं पश्यामि, तस्मिन् स्वप्ने मामेव व्याघ्रः अनुधावति, भवन्तं न अनुधावति। एवं किमर्थं भवति? बहुविध भ्रमाणां बहुविधानि कारणानि भवन्ति। यः भ्रमः अव्यवस्थित कारणोद्भवः भवति, सः भ्रमः अपि अव्यवस्थितः भवति। वैयक्तिक कारणानि। सः किमर्थं भ्रमः वैयक्तिकः इत्युक्ते तस्य भ्रमस्य कारणमपि वैयक्तिकम्। तदेव भवतः दोषकारणेन भवान् स्वप्नं पश्यति, सः दोषः मयि न भवति, अतः अहं स्वप्नं न पश्यामि। एवं यस्य भ्रमस्य कारणमपि नियतं भवति, नियतम् इत्युक्ते व्यवस्थितं भवति, सः भ्रमः अपि व्यवस्थितः एव भवति। उदाहरणं वदामः इत्युक्ते एतस्य प्रपञ्चस्य उदाहरणं खण्डनखण्डकाद्यकारः वदति। एषः प्रपञ्च अतीव व्यवस्थितः अस्ति। अत्र कुत्रापि एतेन कारणेन वयं मिथ्यात्वम् आरोपयितुं न शक्नुमः इत्यस्य कारणम् एतस्य कारणमपि अतीव व्यवस्थितम् अस्ति। शास्त्रे उदाहरणं वदति रक्तस्फटिकम् इति प्रसिद्धम् उदाहरणम्। स्फटिकः कथं रक्तः भवति? तत्र तस्य पृष्ठतः जपाकुसुमम् अस्ति। जपाकुसुमम् इत्यतः तत्र स्फटिकः अपि रक्तः भवति। अतः चिन्ता न कार्या। भ्रमस्य कारणं नियतं चेत् भ्रमोऽपि नियतः भवति। इदानीं समग्रमपि जगत् दृश्यं व्यवस्थितं दृश्यते इत्युक्ते तस्य कारणमपि व्यवस्थितम् इति अस्माभिः अङ्गीकरणीयमेव। वेदान्तं मतानुसारं एषेव सिद्धान्तः अस्ति। अतः जगतः सत्यत्व सिद्धान्तं प्रति अस्माभिः गन्तव्यं नास्ति। ओ एतेन कारणेन जगत् सत्यम् इति अस्माभिः चिन्तनीयं नास्ति। जगत् मिथ्यात्व सिद्धान्तं गृहीत्वैव एषा व्यवस्था भवितुम् अर्हति। कथम्? एतावदेव कर्तुं शक्यते इति मिथ्यात्ववादिनां कृते सः अलङ्कारः, सत्यत्ववादिनां कृते एव कष्टम्। सामान्यतया एकस्य लक्षणं करणीयम् इत्युक्ते लक्षणसमन्वय व्याप्ति अव्याप्ति इत्यादिकं न भवेत्, तत्र दोषाः न स्युः। यदि दोषाः भवन्ति पुनः लक्षणं निर्मातव्यं, भवन्ति चेत् पुनः अस्माभिः लक्षणं रचनीयं, पुनः पुनः परिष्कारः करणीयः।
यावद्वा लक्षणं करोतु तत् न तिष्ठति इति बोधयितुमेव एषः खण्डनखण्डकाद्यम् इति ग्रन्थं रचितवान्। तर्कशास्त्रे तत्र एक विषयः अस्ति, निग्रहस्थानम् इति एकः विषयः अस्ति। तत्र तर्कशास्त्रसम्बद्धशास्त्रे वदति सदसि केचन प्रश्नाः न प्रष्टव्याः इति निग्रहस्थानम् इति उच्यते। किमर्थमेवम् उच्यते इत्युक्ते तद् तादृशमेव, ते प्रश्नाः न प्रष्टव्याः। तर्हि ते प्रश्नाः वा न वा इत्युक्ते ते प्रश्नाः एव। उदाहरणार्थं जीवब्रह्मणोः अभेदः, घटपटयोः भेदः इत्युक्ते तत्र एवं न प्रष्टव्यं भेदः भिन्नो वा, वयं भेदः इति वदामः, भेदः इति पदार्थः भिन्नो वा अभिन्नो वा इति प्रश्नः न करणीयः। किमर्थं प्रश्नः न करणीयः इत्युक्ते तस्य नाम निग्रहस्थानम्। किमर्थम् इत्युक्ते एतत् पार्श्वे विद्यमानस्यापि उत्तरं नास्ति, यस्तु उभयोः समो दोषः। तादृशानां प्रश्नानाम् उत्तरम् अत्रापि नास्ति तत्रापि नास्ति। खण्डनखण्डकाद्यकारः किं करोति, तादृशान् प्रश्नान् एव उपस्थापयति, तादृशानां प्रश्नानाम् आवलिमेव सः कृत्वा पृच्छति। एवं चेत् शास्त्रसम्प्रदायानुसारं दोषः खलु इत्युक्ते तत्र अवधातव्यं, ते किमर्थं न प्रष्टव्याः इति चेत् तेषाम् उत्तरं नास्ति इत्यतः। मम दृष्ट्या तेषां प्रश्नानाम् उत्तरं नास्ति इति मम महान् सन्तोषः। कारणम् अहं जगन्मिथ्यात्वं, जगतः अनिर्वचनीयत्वं साधयितुमेव अहम् अत्र आगतवान् अस्मि। किन्तु ये तद्विरुद्धपक्षीयाः सन्ति तेषां कृते कष्टमस्ति। लोके वस्तुतः सर्वेषां पदार्थानामपि स्वरूपम् इदम् इत्थम् इति यदि निरूपयितुं कश्चन प्रभवति तर्हि कुत्रापि समापनमेव न भवति। सर्वपदार्थानाम् अनवस्थादोषः सम्भवेत् इति निरूपणार्थं तेन एवं क्रियते, मया ग्रन्थरूपेण एवं क्रियते इति सः वदति। श्रुतिप्रतिपाद्यस्य जगन्मिथ्यात्वसिद्धान्तस्य अनिर्वचनीयत्वसिद्धान्तस्य च बहु अनुकूलता अस्ति इत्यतः एषः ग्रन्थः तेन विरचितः। शास्त्र कथं शास्त्र ग्रन्थ प्रणयन शैली अस्ति इति वयम् अवगन्तुं शक्नुमः। तस्य एकमेव लक्ष्यं किं, जगन्मिथ्या इति मिथ्यात्वसिद्धान्तः अस्माकं बुद्धिम् आरोपणीयः। अतः स उत्तरमेव न ददाति, परमतखण्डनाय प्रवृत्तानि स्वमते एव प्रमेयाः एव न सन्ति। यतः अभीष्टसिद्धावपि खण्डनानाम् अखण्डी राज्ञामिव नैव आज्ञा। स वदति राज्ञाम् आज्ञा नैव अखण्डी मया, यथा राज्ञाम् आज्ञा नैव अखण्डी, राज्ञाम् आज्ञाः न खण्ड्यन्ते, तथा खण्डनानाम् अभीष्टसिद्धावपि इत्यत्र स्वातन्त्र्यम् इति अध्याहर्यम्। खण्डनयुक्तीनां स्वातन्त्र्यस्य खण्डनम् अहं कदापि न करोमि। खण्डनयुक्तयः यत्र कुत्रापि गच्छन्तु, परमतानां खण्डनाय मया याः उक्तयः प्रतिपादिताः ताभिः युक्तिभिः केवलं न परमतानि अपि तु स्वमतानि अपि खण्ड्यन्ताम्। एवं कोऽपि आचार्यः उपदेशं करोति वा, आचार्यः उन्मत्तः वा इति, स्वमतखण्डनाय, तत्र स्वमते विद्यमान मतखण्डनाय इति न, स्वमते विद्यमानानां प्रक्रियाणां खण्डनाम्। स्वमतं किम्, अद्वितीयम् आत्मतत्त्वम्, समाप्तम्। आत्मतत्त्वम् अद्वितीयं चेत् अनन्तरम् अस्य जगतः व्यवस्थापनं करणीयं, तदर्थं क्रियमाणाः प्रक्रियाः अपि तावदेव कार्याय भवन्ति इति अहमपि जानामि। मया प्रयुज्यमानाभिः प्रक्रियाभिः अस्य अत्र अभिमानः अपि करणीयः इति नास्ति। भवानेव भवतः प्रक्रियाभिः भवान् अभिमानं कुर्यात्, न वा मया प्रयुज्यमानाभिः अस्य जगतः व्यवस्था भवितुम् अर्हति इत्यत्र मम सन्तोषः अस्ति। न शक्यते इत्येव मम सिद्धान्तः। यः जगतः व्यवस्थापनं करोमि इति सिद्धः तस्य पराजयः भवति। एवं सः वदति। एवं व्यवस्थापने याः प्रक्रियाः उपयुज्यन्ते, अविद्या प्रक्रियाः निरन्तरं करणीयाः। ममापि तत्र कष्टमस्ति प्रमाणानां विषये, मोक्षः प्रमेयो वा न वा इत्यादिषु, किन्तु एतानि मम दृष्ट्या भूषणम्, अलङ्कारः,
भवतां तु न खण्डनयुक्तीनाम् अभीष्टं किं परमत निराकरणमेव भवतु। एतत् सिद्धं चेत् तत्र स्थगनीयं नास्ति। सः वदति ताभिः युक्तिभिः स्वमतस्य प्रक्रियाः अपि कथम् अनिर्वचनीयाः इति निरूपयतु। तत्र कोऽपि निरोधः नास्ति। निषेधः कियत् पर्यन्तम् इत्युक्ते स्वप्रक्रिया खण्डनमपि सरलं दृश्यमानं सर्वेषां दृश्यमानानां निषेधः। तत्र काचित् इदानीम् अस्मिन् श्लोके वयं दृष्टवन्तः न भूमिर्न तोयं न तेजो न वायुः उदाहरणार्थं। तर्हि यद्यत् पश्यामि सर्वस्य निषेधं करोमि वा इत्युक्ते तत्र काचित् शास्त्रस्य एकस्तोत्रग्रन्थस्य प्रणयनस्य पृष्ठतः अपि काचित् प्रक्रिया अस्ति। यद्यत् पुरतः दृश्यते तत्सर्वं खण्डनीयम् इति न, व्याख्यातॄणां प्रथमम् अवतारिका द्रष्टव्या। एतस्य मधुसूदन सरस्वती स्वामिनां भाष्यमपि अस्ति। मननाय सौकर्याय भवन्ति। तदर्थमेव स्तोत्रग्रन्थविषये केवलम् अद्य उल्लेखः क्रियते। कथं मननं करणीयम्, एवम् आत्मतत्त्व मननाय श्रुतितात्पर्य निर्णयः तदनुकूल प्रक्रियाणां निर्णयः इति कार्यद्वयमस्ति वेदान्त ग्रन्थे। तदेव अत्र लिखितं वेदान्त ग्रन्थानां प्रस्थानद्वयम्। एकं तु श्रुतितात्पर्य निर्णयः, अन्यत् तु तदनुकूलानां प्रक्रियाणां निर्णयः। तदेव श्रुतिप्रस्थानम्, अन्यदस्ति विवरणप्रस्थानम्। प्रस्थानद्वयं द्विधा प्रस्थीयते मुमुक्षुभिः। भामती प्रस्थानं श्रुति प्रस्थानम् इति उच्यते। तद् किं वदति? श्रुति तात्पर्यमेव निर्णयति। ब्रह्मसूत्र भाष्यस्यैव व्याख्यानं सः कृतवान्। विवरणकारः एव श्रुति तात्पर्य अपेक्षया प्रक्रियाणां मूलं पंचपादिकाकारः इति वदति। पंचपादिकाकारः स एव एतस्य आरम्भः, प्रक्रियाकारस्य आरम्भः स एव। एतत् मननं कर्तुं सरलं स्यात्। तदर्थम् एतादृशानि स्तोत्राणि रचितानि। यतः ग्रन्थजालं महारण्यं चित्तभ्रमणकारणम् इति वदति। एतादृश ग्रन्थानां परिशीलनं कृत्वा वेदान्तशास्त्रस्य परिशीलनं समग्रं विधाय कदा अहम् आत्मतत्त्व निरतः भवामि? तदर्थं किञ्चित् संक्षेपेण मया अवगन्तव्यम् इत्येतदर्थम् एवं मननाय सौकर्यं कृत्वा मम अनुभवाय प्रयोजनाय इति भवन्ति इति विचिन्त्य स्वीकरणीयम् इति। तत्र एवं संग्रह मननाय अनुसन्धानाय गुरुमुखेन तदर्थमपि काचित् प्रक्रिया अस्ति। गुरुमुखेन आत्मतत्त्वं गृहीत्वा यः पुरुषः सिद्धः अस्ति तस्य कृते एतानि उपयोगाय भवन्ति। एतादृशानि स्तोत्र रत्नानि अपि उपयोगाय भवितुम् अर्हन्ति। अहम् अत्र संक्षेपेण कानिचित् कार्याणि वक्तुम् इच्छामि। यत् वर्ग आरम्भे संजीव महोदयेन यानि यानि दर्शनानि दर्शितानि तत्र तेषां किञ्चित् विवरणं कृत्वा कथं तत्र वेदान्त मतं तिष्ठति इति मात्रं निरूप्य अद्य अहं विरामं करोमि। तत्र प्रारम्भः अस्ति देहात्मवादः इति। तत्र प्रथमम् आरम्भः कृतः अस्ति। देहातिरिक्त सगुणात्मवादः, एतस्य निराकरणं कथं, मन आत्मवादः, एवं बहुविधाः वादाः। चार्वाकमते प्रथमम् अस्ति। यदा स उक्तवान् चार्वाकमतं, ततः प्रारम्भः। तत्र देहात्मवादः आरब्धः अस्ति। यतः सर्वस्य प्रथमम् आरम्भः करणीयः देहतः। यतः प्रसक्तस्य प्रतिषेधः कर्तव्यः इति वदन्ति। इदानीम् अहम् एकं पुस्तकं प्रदर्श्य एषः घटः न इति अहं वदामि चेत् कोऽपि न वदति। एषः किमर्थम् एतद् एवं वदति? अत्र कोऽपि न उक्तवान्। प्रतिषेधानामपि प्रसक्तिः स्यात्, नो चेत् वाक्यं व्यर्थं भवेत्। अतः सर्वेषु शास्त्रेषु एषः आत्मवादः अङ्गीकृतः अस्ति। किन्तु स आत्मवादः कुत्र आगत्य तिष्ठति इत्युक्ते यदा स्वस्थानं प्राप्नोति सः तत्र स्थगयति। चार्वाकाः
आत्मवादं कुत्र स्थगितवन्तः? देहे स्थगितवन्तः। आत्मवादः इति विषयः सर्वेषाम् अस्ति, सर्वेपि वयं चिन्तयामः इति आरम्भस्तरे एकः वादः एव, शरीरमेव आत्मा इति तिष्ठति। दृक् दृश्यम् इति विषयद्वयम् एवं प्रारम्भः करणीयः। कथं विचारस्य प्रारम्भः करणीयः इत्युक्ते शरीरात् अस्य प्रारम्भः करणीयः। जडवस्तु आत्मा इति कोऽपि न वदति। सर्वे किं वदन्ति? अहमेव आत्मा इत्येव तत्र भ्रमः अस्ति। बहिर्विषयेषु वैराग्य सम्पादनाय प्रथमं किं? बहिरेव अटनं कुर्वतः मनसः परिवर्तनं कृत्वा देहस्य निमित्तं यः प्रयत्नं करोति सः श्रेयानेव खलु। अतः न्यूनातिन्यूनं प्रारम्भाय शरीरवादः, देहः एव आत्मा इति वादः, देहात्मवादः आरम्भे अस्ति। शरीरम् आत्मा, शरीरम् अस्ति इत्यतः बाह्याः सर्वे व्यवहाराः दृश्यन्ते, अतः एतदेव प्रारम्भः इति प्रथमं मतम्। तदा अनन्तरम् एकं मतम् आगच्छति, एवं न शरीरं सर्वम् अस्ति चेदपि तत्र विद्यमानानि इन्द्रियाणि यदि निर्व्यापाराणि भवन्ति तर्हि ज्ञानं नोत्पद्येत। अतः इन्द्रियाणि आत्मा इति द्वितीयः चार्वाकः वदति। किन्तु तत्र समस्या का भवति इत्युक्ते बहूनि इन्द्रियाणि सन्ति, तेन कारणेन अनेकात्मवादः इत्यादि समस्या अत्र भवितुम् अर्हति। इदानीम् एतत् सर्वं किमर्थम् इत्युक्ते आत्मा केन रूपेण भवति इति अहं कृत्वा गच्छन्नस्मि। तर्हि एतद् द्वितीयम् इन्द्रियात्मवादः। बहूनाम् इन्द्रियाणां सत्त्वात् अनेकात्मापत्तिः, अनेकात्मत्वम् इति आपत्तिः स्यात्। मनः निर्व्यापारं चेत् किमपि ज्ञानं न भवति। यतः स्वप्ने इन्द्रियाणि अपि विना मनः कार्यं करोति। एकत्र एकाकी उपविशति, तत्र किमपि इन्द्रियसाहाय्यं विना अन्तः एक फैक्ट्री चलति, मनः अन्तः कार्यं करोति। अतः मनः आत्मा इति अग्रिमः वादः उपस्थापितः अस्ति। मन आत्मवादः। तत्र काश्चन समस्याः सन्ति। किमस्ति इत्युक्ते मनः ज्ञानस्य कारणं, मनः ज्ञानकर्तृ न उपकरणत्वेनैव सिद्ध्यति। तदेव वदति धर्मिग्राहक मानसिद्धम् इत्युक्ते ज्ञानकरणकं मनः, ज्ञानकर्तृ न, तदेक टूल् एव अस्ति। यतः लोकः दृश्यते इत्युक्ते ज्ञानमस्ति इत्यतः दृश्यते। अतः ज्ञानमेव आत्मा इति अग्रिमवादं प्रति गच्छति। तस्य वादस्य नाम क्षणिक आत्मवादः। बौद्धाः वदन्ति एतत् ज्ञानमस्ति इत्यतः एव सर्वं पश्यति, अतः तत् ज्ञानमेव आत्मा, आत्मस्वरूपं पृथक् अन्यत् न स्वीकरोति, ज्ञानमेव आत्मा इति सः स्वीकरोति। एतदपि दोषाय भवति। यतः क्षणिकं चेत्, आत्मा क्षणिकः चेत् अनित्यः एव भवति। कारणं तत्र समस्याः भवन्ति। संस्काराः कुत्र जायन्ते, जन्मान्तर संस्काराः एते कुत्र भवन्ति, स्थिरं किञ्चित् अधिष्ठानम् अपेक्षितं यत्र एते संस्काराः उत्पद्येरन् तत्र कणिकात्मवादः तत्र न तिष्ठति। अतः तदपि दोषाय इति वदति। अग्रिमः वदति नैयायिकः। तज्ज्ञानं सः वदति। नैयायिकस्य मतं किम्? अग्रिमं प्रति वयं गच्छामः। तज्ज्ञानं यत्र उत्पद्यते सः आत्मा इति नैयायिकाः वदन्ति। ते वदन्ति क्षणिकविज्ञान आश्रयः आत्मा इति तार्किकवादः। ज्ञानाधिकरणम् आत्मा इति ते वदन्ति। ज्ञानस्य अधिकरणमेव आत्मा। अग्रे कः इत्युक्ते प्रभाकरः। भट्टमतः तु गतः। प्रभाकरः किञ्चित् तस्य विश्लेषणं करोति। प्रभाकरः नैयायिकस्य मते ज्ञानं स्वप्रकाशं न, ज्ञानम् अस्ति इति बोधयितुम्
अन्यबोधस्य आवश्यकता अस्ति इति अर्थः। स्वप्रकाशत्वं नास्ति आत्मनः। तर्कमते ज्ञानम् अन्यज्ञानेन ज्ञायते, तदा किमपि एकं वा वस्तु स्वप्रकाशं स्यात्, नो चेत् किं भवति, एतत् तेन ज्ञायते तत् एतेन ज्ञायते इति अनवस्था दोषः भवति। एवं न भवेत्। अतः आत्मज्ञानयोः मध्ये किमपि एकं वस्तु स्वप्रकाशत्वेन अङ्गीकरोतु इति उक्त्वा प्राभाकरमीमांसकाः ज्ञानं स्वप्रकाशम् इति उक्तवन्तः। आत्मा न आवश्यकः, ते आत्मानं न अङ्गीकुर्वन्ति। तान् प्राभाकरान् खण्डयति साङ्ख्यः। सः साङ्ख्यः वदति भवतः मते अनावश्यकं गौरवम् अस्ति। गौरवम् इत्युक्ते किम्? यद् वस्तु एकम् इति प्रतिपादयितुं शक्यते तत् द्वयम् इति प्रतिपादनं सामान्यतया शास्त्रगौरवम्। लघुभूतग्रहणमेव मनसः स्वभावः, सम्प्रदायः अस्ति। अतः आत्मा स्वप्रकाशज्ञानस्वरूपः इति वदतु इति साङ्ख्याः निर्गुणः निर्धर्मकः इत्यादिकं साङ्ख्याः उक्तवन्तः। बहु समीपं वेदान्तमतस्य समीपं प्राप्तवन्तः। वेदान्तमतं न। वेदान्ती किं वदति? जगन्मिथ्यात्वं वदति। तत् मतं साङ्ख्यं न अङ्गीकरोति। तत्र दोषः जातः इति साङ्ख्यमते सम्यक् निरूपणं न कृतं। परस्परं विरोधाः सन्ति, विप्रतिषेधाः सन्ति। तदेव सूत्रकारः लिखति, विप्रतिषेधाच्च असमञ्जसम् इति। परस्परं विप्रतिषेधः अस्ति इति तेष्वेव विप्रतिषेधः। आत्मा स्वप्रकाश ज्ञानस्वरूपः, ज्ञानस्वरूपम् एतत् वेदान्तिनां मतम्। तेन जगत् कथं दृश्यते? स्वयं प्रकाशमान स्वप्रकाशमान रूपेण आत्मना ज्ञायते। तदा कश्चन प्रश्नः, आत्मा अणुर्वा विभुर्वा? विभुः नाम व्यापकम्, अणुः नाम सूक्ष्मम्। यदि विभुः तर्हि तस्य सम्बन्धरहितं वस्तु प्रपञ्चे एकं वा भवति वा? न भवति। तर्हि किमर्थं भवान् सर्वज्ञः नास्ति? ज्ञानस्य विषयस्य च सम्बन्धः उपकल्पनीयः। स्वप्रकाश ज्ञानस्वरूपस्य विषयस्य च कश्चन सम्बन्धः काल्पनिकः तात्कालिकः भवति इति वक्तव्यम्। कः सम्बन्धः? एतदेवं वदामः चेत् एतत् अद्वैतसिद्धिं प्रति गच्छति। दृक् दृश्य सम्बन्ध भङ्गः इति किञ्चित् प्रकरणम् अस्ति। स्वप्रकाश ज्ञानस्य सम्बन्धेन विषयाणां प्रकाशनम् इति वक्तव्यम्। तत्र विवादः। सः सम्बन्धः कः? संयोगः वा, समवायः वा, विषयविषयीभावः वा इत्युक्ते सः सम्बन्धः पारमार्थिकः सम्बन्धः न, काल्पनिकमेव। दृश्यत्वात् मिथ्या। दृक्स्वरूपस्य आत्मनः सम्बन्धादेव दृश्यत्वम्। कः सम्बन्धः इत्युक्ते तदेव ह्यः यथा उक्तम्, अयसः दग्धृत्वाश्रयत्वं यथा अस्ति स एव विषयः अद्य आध्यात्मिक तादात्म्य सम्बन्धेन द्वयोः सम्बन्धः। दृग्दृश्ययोः सम्बन्धः आरोपित तादात्म्य रूपेण विद्यते। एतेन प्रकारेण आत्मा विषयः च सम्बद्धौ। एवं वयं चार्वाकमतादारभ्य एकमेकमेकं मतं दृष्ट्वा इदानीं वेदान्तिनाम् अस्माकं मतं प्रति आगतवन्तः। अतः एतेन कारणेन प्रपञ्चः दृश्यते, तेनैव जगन्मिथ्यात्वं सिद्ध्यति। साङ्ख्यस्य कुत्र समस्या इत्युक्ते सः द्वयोः सम्बन्धस्य स्वरूपं न वीक्षितवान्। योगी साङ्ख्यस्य दृग्रूपं सम्यक् परीक्षितवन्तौ। तदा द्रष्टुः स्वरूपे अवस्थानम् इति योगसूत्रेऽपि अस्ति। तत्र दृश्यस्य स्थितिं न लक्षितवान्। दृशः दृश्यस्य च सम्बन्धे आलोचिते सत्येव एतत् ज्ञातुं शक्यते। द्वयोः सम्बन्धः काल्पनिकः इत्युक्ते सम्बन्धिनोः मध्ये अन्यतरः काल्पनिकः स्यात्, अपरमार्थः स्यात्। तर्हि अत्र द्वयोः मध्ये दृश्यं मिथ्या इति निर्णयो जातः। एवम् आत्मस्वरूपं मात्रं सत्यम् इति निरूप्य
यद्यद् अनात्म स्वरूपमस्ति तत् सर्वं निषेधार्हं भवति। यावत् पर्यन्तम् एतत् दृक् स्वरूपं विना विद्यमानम् अन्यत् सर्वमपि स्वरूपं वयं निषेद्धुं शक्नुमः, यावदपि वयं निषेधं तेषां सर्वेषां वस्तूनां कर्तुं शक्नुमः। एवं मननं कृत्वा आत्मस्वरूप प्रकाशाय एतत् वेदान्तशास्त्रम् आरब्धं। तत्र एवं आरम्भे यथा उक्तं निषेधमुखेन ज्ञानस्य प्राप्तिः इत्येतस्य संगतिः मननाय कल्प्यते इति अत्र अस्माकं सिद्धान्तः अस्ति। एतस्य वयम् अनुवर्तनं करिष्यामः अग्रे। एतद् वेदान्त प्रतिपाद्य विषयः, श्रुति विषयः कथम् उपनिषत्सु प्रतिपादितः अस्ति तस्य रसः अपि कश्चन ज्ञातव्यः। एवमेव वेदान्त प्रक्रियाणां विषयेपि अस्माभिः किञ्चित् अवगन्तव्यम्। एतत् उभयमपि मनसि निधाय वयं श्वः आरभ्य किञ्चित् विचारप्रवृत्तिम् एतदुभयमपि अग्रे नयामः। वेदान्त परिभाषायाः आधारेण प्रक्रियाः विचाराः, तेन सह उपनिषदः अनुसन्धानम् इत्येतद्द्वयमपि अग्रिमेषु दिनेषु यथा सम्भवं वयं करिष्यामः। ह्यः कश्चन प्रश्नः पृष्टः कार्तिकेय महोदयेन, तत्र अन्तःकरणं चित्तम् इति एतयोः भेदः कः? सामान्यतया अन्तःकरणं चित्तम् इत्येतद्द्वयमपि भिन्नतया न दृश्यते। द्वयोः अपि समानः एव व्यवहारः अस्ति। मनः अपि अन्तःकरणम् अपि वेदान्तशास्त्रानुसारं पर्यायरूपेण एव प्रयुज्यमानौ द्वौ शब्दौ। अन्तःकरणं चैतन्यात् स्फूर्तिं प्राप्य प्रवर्तते, अतः अन्तःकरण विशिष्ट चैतन्यम् अथवा चैतन्य विशिष्ट अन्तःकरणम् इति आध्यात्मिक तादात्म्य संबंधः द्वयोः अस्ति इति तत्र अस्माभिः वक्तव्यं। यतः एतत् जडम् अस्ति, तस्य विचाराः, अन्तःकरणं तु जडम्, एतेन आत्मप्रकाशेन तस्य प्रकाशः इति तत्र वर्णितम् अस्ति। अत्र वयम् अद्य स्थगयामः। साधु।